श्री सुख उवाचे मित्रेगुश्चरिवो दासाच्यवनः तत्सुतो नृपा सुदासका सगदेवो तसौ मगो जन्तु जन्म कृते तस्य पुत्रजतम् तेषाम् यवीयान् नृपदः सुतः पृषदः सुतः द्रुपदो द्रौपदी तस्य दृष्टद्युम्नादयः सुतः दृष्टद्युम्नाद दृष्टकेतुको भार्म्याः पञ्चालकादिमे यो अधमेढवतो ह्यन्ये ऋक्षः संवरणपदः तपत्याम् सूर्यकन्याजाम् कुरुक्षेत्रपदि कुरुः परीक्षित्सुधनुः जज्ञुः निषदः स्वः कुरु सुतः वसुस्तस्योपरिचरो बृहद्रत मुखास्ततः कुशाम्भ मत्स्ये प्रत्यग्ने चेदिपाव्याश्च चेदिपाः बृहद्रथात् कुशाग्रो भूत ऋषभः तस्य तत्सुतः जद्ये सत्यहितो उत्पत्यम् हितोपत्यम् पुण्यवाम् तत्सुतो जगुः अन्यस्याम् चापि भार्यायाम् सकलेब्धे बृहद्रथात् ते मात्रा बहिरुत्सृष्टे जरया चापि संदिते जीवजीवेति क्रीडम् स्या जरासन्धो भवत्सुतः ततश्च सगदेवो भूत सोमवाम् सोमापिः यत्सुतस्रवः परीक्षित अनपत्यो भूत सुरतो नाम जाङ्गवः ततो विदोदकम् तस्मात् सार्वभौ जगसेन तत्तनयः राधिकोतो अयुतो ह्यभूत् ततश्च क्रोधनस्तस्माद् देवादिति देवादितिरमुष्यचे ऋष्यम् तस्य दिलीपोऽभूत् प्रतीपप्तत्वजात्मजः देवापि शन्तनम् तस्य वाक्लीक इति जात्मजाः पितृराज्यम् परित्यज्य देवापि स्तुवनम् गतः अभवच्छन्तनो राजा प्राङ्महाभिषसंहिताः यम् यम् कराभ्याम् पृच्छति जीर्णम् यौवनमेऽपि सः शान्तिमाप्नोति चैवाग्र्याम् कर्मणा तेन शन्तनुः समाब्दावसद्राज्ये नववर्षे यदा विभुः शन्तनुः ब्राह्मणैरुक्तः परिवेप्तायमग्रभुक् राज्यम् देह्यग्रजाजासु पुरराष्ट्रे विवृद्धये एवमुक्तो द्विजैर्ज्येष्ठम् शन्तजामावसोऽब्रवीत् तन्मन्त्रिप्रकृतिः विप्रेहिम् वेदात् विभ्रंसितो गिराम् देववादातिवादान् वेदवादातिवादान् द्वेपदा देवो ववर्षकम् देवापिर्योगमास्थाय कलापग्राममास्थितः सोमवंशे कलौ नष्टे कृतादौ स्थापयिष्यति बाह्लीगात सोमदत्तो भूत भूरि भूरिश्रवाप्ततः सलश्च शन्तनोरासीत् गङ्गाजाम् तीष्णाप्तवान् सर्वधर्मविदाम् श्रेष्ठो महाभागवतः कविः वीरयूदाक्रणीर्येण रामोऽपि युधितोषितः शन्तनो दासकन्याजाम् दव्यः चित्राङ्गदः सुतः विचित्रवीर्यश्चापरजो नाम्ना चित्राङ्गदो हतः यस्याम् पराशरात् साक्षात् अवतीर्णो हरेः कला वेदगुप्तो मुनिः कृष्णो यतोऽहम् विदमध्यगाम् हित्वा पशिष्यान् तैलादीन् भगवान् बादरायणः मह्यम् पुत्राय शान्ताय परम् गुह्यमिदम् जगौ विचित्रवीर्योऽथो वाह काचिदाजसुते बलात् स्वयम् वरमुपानीते अम्बिकाम् बालिके गुवे तयोगो आसक्तहृदयो गृहीतो यक्ष्मणामृतः क्षेत्रे प्रजस्य विभ्रातुः मात्रोक्तो बादरायणः धृतराष्ट्रम् च पाण्डुम् च विदुरम् चात्परीजनत् गान्धार्याम् ृतराष्ट्रत्वजब्दे पुत्रशतम् नृपे तत्र दुर्योधनो ज्येष्ठो दुश्शला चापि कन्यका शापान् मैथुनरुब्धस्य पाण्डोः कुन्त्याम् महारथाः जाता धर्माणिलाम् धर्माणिलेन्द्रेभ्यो युधिष्ठिरमुखास्त्रयः नकुलः सगदेवश्च माद्र्याम् नासम् नासत्यदस्त्रयोः द्रौपद्याम् पञ्च पञ्चभ्यः पुत्रास्ते पितरो भवन् युधिष्ठिरात् पृथिविंजिका श्रुतसेनो मृकोदरात् अर्जुना श्रुतकेतिस्तु शतानेकप्रदाङ्कुलिः सगदेव सुतो राजन् श्रुतकर्म् नादथा परे युधिष्ठिरात् पौरव्याम् देवकोत घटोत्कजः भीमसेनाम् विटिम्बाजाम् काल्याम् सर्वगतः पदः सगदेवात् सुगोत्रम् द्विविधयासूत पार्वती करेणुमत्याम् नकुलो निरमित्रम् वदार्जुनः इरावम् तम् उलूप्याम् वे सुतायाम् बभ्रुवाहणम् मणिपूरपते सोऽपि तत्पुत्रः पुत्र्या सुतः तव तातयम् सुभद्राजाम् अभिमन्युरुजायते सर्वे अतिरथजित् वीरः उत्तराजाम् वतो भवान् परिक्षीणेषु कुरुषु द्रौणिः द्रोणिः ब्रह्मास्त्रतेजसा तम् च कृष्णानुभावेन सजीवो मोचितोऽन्धकात् तवे मे तनयास्तात् जनमे च यपूर्वकाः श्रुतसेनो दीपसेन उग्रसेनश्च वीर्यवाने जनमे जगस्त्वाम् वदीप्ता तक्षकान् निधनम् गतम् सर्पान् वै सर्पयागनौ सघोष्यतीरुषाम् विदः कावशेजम् त्वरोधाय तुरम् तुरगमेधयाट् सपम् तात् पृथिवीम् सर्वाम् दित्वा यक्षति चाब्दरिः तस्य पुत्रश्चतानेको याज्ञवल्क्या त्रयीम् पठम् अस्त्रज्ञानम् क्रियाज्ञानम् शौनकात् परमेश्य परमेश्यति।
सहस्रानीकस्तत्पुत्रगा ततश्चैवाश्वमेव जगा असीमकृष्ण तस्यापि नेमिचक्रस्तु दत्सुदः गजाक्वजे कृतेनव्या कौशाम्ब्यां साधु वत्स्यति। उक्तत्वदश्चित्रदगा तस्मात् कविरतस्सुदः तस्माच्च वृष्टिमां दस्य तुषेणोतय महीपते अनीसुनीधप्तस्य भविता रजक्षुणियन् सुखी नलः परिप्लवः उतः तस्मान् मेधावी सुनयात्मजः नृपं जगत्पतो दूर्वां तिभिः तस्माज्जनिष्यति तिमिः मृगप्रवत्तस्मा शतानीका पुदासदः शतानीका तु दुर्दमनः तस्यापत्यं मही नरः दण्डपानिः निमिस्तस्य क्षेमको भविता नृपः ब्रह्मक्ष क्षत्रस्य वै प्रोक्तः वंशो देवर्षि सत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्तति वै कलौ अथमागत राजानो भवितारो वदामि ते धविता सखदेवस्य मार्जारिर्यक्षुतश्रवः ततोजितायुतः अयुतायुक्तस्यापि निरमित्रो तु तत्सुतः सुनक्षत्रः सुनक्षत्रात् बृहत्सेनोद कर्मजते ततस्तुतं जयाब्धिप्रकाशुदीप्तस्य भविष्यति क्षेमोथयं सुभ्रदत्तस्मात् धर्मसूत्रः समस्ततः सेनोत द्युमदि सुबलो जनिधावदः सुनीतः सप्तजिदते विश्वजिते यद्विपुंजयः भार्गव्रता च भूपालाभाम् द्याः सागस्रवत्सरम् श्रीहरये नमः।